पाठकासनीतया नस्तनमा सन्तम जागिरि सन्ताभिचाकशी जानि भुङ्गरि सन्तहस्ते बिभर्गस्तवे सीमाङ्गरित्रतां कुर्माहि पुंसीः कुरुखं जगत शिवेन वचसा त्वा गिरिशाक्षा पदामसि यथा नः सर्वमि जगत्समगुं सोमन अशदा अधियोचादधिवक्ता प्रथमो दैव्योऽभिगगय हि सर्वाङ्गभस्वाश्च जातु धान्योद्धराचिः परासुवा असौजस्ताम्रो अरुणो बभ्रुः सुमङ्गलः जे चैनगुं रुद्रायभितो दिक्षो श्रिताः सहस्रशो वैखागुं हेदयीमहे असौजो सर्वतनीलग्रीवो विलोहितः ऋतैनङ्गो वयदृसन्नदृसन्नुदः जः सदिष्टो मृगयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीलुके अधोजे अस्य स्तवानो हन्तेभ्यो करन्नमः प्रमुञ्च धनवानस्तमुभयोरार्ण्यो ज्याम्माजाश्च ते हस्तैखवः पराता भगौ पव विजयं धनुः कवृदिनोक्तिशल्यो बारवा उदयाने सन्नस्य जा इखवो आभुर्स्यानि खङ्गधीः जाते हे त्रिमिढुष्टमहस्ते बभूवते धनुः तयसमान् विश्वान् पुस्तमस्मया परिभुज परिते धन्वनो हे दृश्यमान् दृढक्तु विश्वतः अथो जयभुतिस्तवारे अस्मान्निधेहितं वा अवदतीय धनुष्टकुं सहस्राच्च सते खुदे निसिर्जसल्यानां मुखासियो नः सुमना भव नमस्त आयुधाय नात्यताधिश्रवेभ्याभ्यामुतते नमो बाहुभ्यान्दवधन्वने मानो महन्दमुतमानो अर्भकं मान उझन्दमुतमान उझिदं मानो बधिः पितरं मोदमातरं मानः प्रियस्तनवो रुद्ररीरिकः मानस्तोकेतनये मान आयुखिमानो गोकुमानुसुखुरीरिकः मानो वीरारुद्रभामिनो पदिहरिघमन्तः समित्वा हवामहे नमो हिरण्यबाहवे सेनान्यदिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः ससृञ्जराय दुहीमते पथीनां पतये नमो नमो हरिकेशायोपवीतने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्या हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः श्रोताय हन्तै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वायुसितयो खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्भोगाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सतवानां पतये नमो व्याधिनीयाभ्याधिनीतये नमो नमो निभङ्गिणे कगुभायस्तेना नमो नमो निचेरवे चरण्यानां पतये नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निगङ्गिणे बुद्धिमते तस्कराणां पतये नमो नमः श्रीगायेभ्यो जिघागुं सद्विश्रुतां पतये नमो नमो श्रीमद् पतये नमो नमः नमो उखड़े खिड़गी ओम नमो उखड़ी खिड़े गिरिचराय कुरुञ्जानां पतये नमो नमाय मधुरो धन्वभ्यश्चो नमो नमः आतनवानेभ्यः प्रत्यानेभ्यश्चो नमो नमः आयचद्रोसद्भ्यश्चो नमो नमः वृषद्भ्यश्चो नमो नमः स्वपद्भ्यो जागृभ्यश्चो नमो नमः शयानेभ्यः आशीनेभ्यश्चो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चो नमो नमः सभाभ्यः सभापतिभ्यश्चो नमो नमो स्वेभ्यो स्वपतिभ्यश्चो नमो नमः आभ्याधिनीभ्यो विभित्तिभ्यश्चो नमो नमो उग्रभिस्त्रिगुंहतिभ्यश्चो नमो नमो गणेभ्यो गणपतिभ्यश्चो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्चो नमो नमो वृषभतिभ्यश्चो नमो नमो वीरूप
स्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमो रथिभ्यो अरथिभ्यो नमो नमः क्षत्रिभ्यः संग्रहितृभ्यो नमो नमो महादेव अर्भकेभ्यो नमः नमः सचर्यो रथकारेभ्यो नमो नमः कुलालेभ्यः कर्मरेभ्यो नमो नमो निखादेभ्यः पुंजिष्ठभ्यो नमो नमः स्वानिभ्यो मृगयुभ्यो नमो नमः स्वभ्यः स्वपतिभ्यो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय चासितिकण्ठाय च नमः कवर्दिने च वियुक्तकेशाय च नमः सहस्राक्षाय च सदधनमने च नमो गिरिशाय च शिवदुष्टाय च नमो मिरुष्टमाय चेतुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च वृद्धे च नमो ज्ञाय प्रथमा च नमः आशवे च जीराय च नमः शीघ्राय च सिद्ध्याय च नमः ऊर्च वसन्याय च नमो नाम्याय च दूत्याय नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च परभाय च नमो जघन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोकाय च वसन्याय च नमः उर्वज्याय च कल्याय च नमो वन्याय च नमो गच्छाय च नमः श्रवाय च परिश्रवाय च नमः आसुखेणाय च सुरधाय च नमः सुराय च वेदिने च नमो पिल्मिने च गवचिने च नमो बर्मिणे च बरुथिने च नमः श्रुताय च श्रुसेनाय च नमो दुध्रियाय च हनन्याय च नमो धिश्रवे च परमिषाय च नमो निघाङ्गिणे चेकुलिमते नमस्ति चढ़े के बेचायुधिने च नमः सौभाय सुधन्वने नमः श्रुध्याय च पद्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादुयाय च वैसन्ताय च नमः कूप्याय च वाट्याय च नमो दूध्र्याय दत्त्याय च नमो मेघ्न्याय च ऋतुद्याय नमो च नमो वार्घ्याय च वार्घ्याय च नमो भात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च राय च नमः संगवे वसुपतये च नमः घ्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीसे च नमो वृक्षे विहर्येसे नमस्तराय नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च ओम नमः पार्याय च नमः भद्राय चोत्राय च नमः तीर्थ्याय च कुल्याय च नमः सस्याय च भिन्न्याय च नमः सिक्त्याय प्रभजाय च नमः विगुंशीलाय च क्षयणाय च नमः कपर्दिने च पुलस्ताय च नमः इरुडाय च प्रबद्धाय च नमो प्रजाय गोष्ठाय च नमः तल्प्याय च गिरिजाय च नमो ऋतुज्याय च निगुख्याय च नमः काट्याय च कवरेष्ठाय च नमः शुष्क्याय च हृत्याय च नमः पाकुंसव्याय च रसाय च नमो लोत्याय च लम्प्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पडसराय च नमः ऊर्ध्वनाय च विघ्नते च नमः आकितते च प्रकिदते च नमः इकुभ्यो धरुभ्यो नमो नमो वः कीर्केभ्यो देवा नागमहदेवनो विचित्केभ्यो नमो विशुद्धकेभ्यो नमः आनिधतेभ्यः ओम ग्रापे अंधसस्पदे दरिद्रनीललोहित आसां प्रजानामेघं वसूनामभिर्मारोन्मोचनः किञ्चनामरुद्राय भवसे कवर्दिने क्षयपीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विष्णुशङ्करा जाते शिवा तनोः शिवा विस्वाहा भेघरी शिवा रुद्रस्य भेघरी दयानो मृगजीवसे परिणो रुद्रस्य हेतुर्निरतो परिवेगस्य दुर्मतिरघायोः अवस्थिराम भद्रसंघुमान् विभवस्तोकायतनयाय मृडमिढुष्टं शिवतं शिवो नः सुमना भव परमे वृक्ष आयुधं घग्निं वसान आदर्विनाकं विप्रदागहि विकिरुद्रलोहित नमस्ते अस्तु भगवः जास्ते सहस्रकुम्भेतयों पश्वानि उपन्तुताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामिशानो भगवः पराचीना मुखाकृति असंख्याका सहस्राणि जे रुद्रदिभूम्यां माते घातुं सहस्रयोजने वधन्वानि तन्मसे अस्मिन् महद्दैडवे अन्तरिक्षे भवा अधिके घातुं सहस्रयोजने वधन्वानि तन्मसे नीलग्रीवाः सिद्धिकण्ठाः दिवगुं रुद्र उपसृताः ते घातुं सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वथा क्षमाचराः ते घातुं सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे खुशसिञ्जरा नीलग्रीवा विलोहिताः ते घातुं